లేదు అలా మొత్తం ఏం చేసిరు ఎలా వచ్చారు उमामहेश्वराभ्यां नमः विजयसुन्दराभ्यां नमः वाणिज्यगर्भाभ्यां नमः अरुन्धतिविशिष्टाभ्यां नमः नमः वामाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्कराय नमः वासुदेवाय नमः पृथ्वीनाय नमः धर्म पुरुषोत्तमाय नमः लोक्यानाभ्यमाय नमः अच्युताय नमः जनार्दनाय उपेन्द्राय श्रीकृष्णपरब्रह्मणे नमः शुभाभ्यर्थं शुभेन्द्रिय गौरवमूर्त्या जम्बूद्वीपे प्रथमवर्षे प्रदत्ते मेरोर्दक्षिणविभूतिमध्ये समस्तयोदा ब्राह्मण हरिहर समितो ब्राह्मण स्मृतवर्तमान विश्रे प्रभवाद संवत्सराणां मध्ये विश्वासनाम संवत्सरे उत्तरायणे ग्रीष्मऋतु आषाढ मासे शुक्लपक्षाध्याये दिने चम्यावध्यवासरे भृगुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्णे मंत्र विशेषण विशिष्टायां शुभतिथौ अस्य देवदेवकाण्डकोटिब्रह्माण्डनायकस्य सद्गुरुसायिनाथ देवता समितो गुरुपौर्णसन्दर्भसमये गुरुचरित्र पारायणांगत्वेन सायनासायचरित्र पारायणांगत्वेन सप्ताह पारायणांगत्वेन द्वितीय दिवसे अस्य मायमान्यस्य मधुबाल गोत्रोद्भवस्य युवाणि नरसिंहराव नामधेयस्य जन्मदिन समये परिपूर्णायुष्याभिवृद्ध्यर्थं मनोवाञ्छाप्रसिद्ध्यर्थम् अस्य मायमान्यस्य मैत्रेयमारुष गोत्रोद्भवस्य नरसिंहनामधेयस्य प्रवृत्ति पुष्पलतानाम्नि सकुटुम्बस्य क्षेमस्थैर्यधैर्यविजयारोग्य ऐश्वर्याभिवृद्ध्यर्थं सेवायमानस्य वसूल गोत्रोद्भवस्य किरण्नामधेयस्य धर्मवती सागरिकानाम्नि सकुटुम्बस्य क्षेमस्थैर्यविजयारोग्यर्थम् अस्य मायमान्यस्याः काशीर गोत्रोद्भवस्य विद्यासागरनामधेयस्य धरणिजातमवतीहमेयस्य सकुटुम्बस्य ऐश्वर्याभिवृद्ध्यर्थम् मायमान्यस्य नामधेयस्य गंगूबाई धर्मवतीहमेयस्य सकुटुम्बस्य ऐश्वर्याभिवृद्ध्यर्थम् पौरुषवती गोत्रोद्भवस्य नरेश नामधेयस्य ममता धर्मवतीहमेयस्य सकुटुम्बस्य ऐश्वर्याभिवृद्ध्यर्थम् शिवाक्षर गोत्रोद्भवस्य श्रीनिवास नामधेयस्य लक्ष्मी धर्मवतीहमेयस्य भारत गोत्रोद्भवस्य विनोद कुमार संध्यारण सकुटुम्बस्य क्षेमस्थैर्यविजयारोग्यर्थं सेवायमानस्य शिवपञ्चाक्षर गोत्रोद्भवस्य अरविन्द कुमार नामधेयस्य श्रीदीप्ति धर्मवतीहमेयस्य
नकुटुम्बस्य क्षत्रियावृत्तमस्य वयस्य मुद्रुलगोत्रोद्भवस्य कान्तारनामधेयस्य सर्वपत्नी ज्ञानेश्वरी नाम्नीं सकुटुम्बस्य क्षेमस्तरेश्वर्यावृत्तम् असेवायमानस्य नानागोत्रोद्भवस्य नानासायचरित्र पारायण भक्तानां क्षेमस्तैर्धैर्यविजयारोग्य ऐश्वर्यावृत्तम् लोककल्याणार्थम् भवावाजस्य संगते दधिग्रावर्णो अकारजं विष्णोरच्चवाजिनः सुरभिनो मधुवातारुदायते मधुश्चरन्ति सिन्धवः माधीर्न सन्तोषधी मधुनक्तमुतोषधि मधुमत्पार्थिव गौरजः मधुध्यौरस्पुनः मधुमात्मो वनस्पति मधुभाग्मसूर्य माधुर्गावो भवन्तु नः साधु प्रवस्य दिव्याय जन्मने स्वाधुरिन्दाय रहवेतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतिर्मधुमाघुमधाभ्यः इति पंचामृत स्नानं समर्पयामि या फलीया फला पुष्पाया च पुष्पिणी बृहस्पति प्रसूदास्थानो पंचकुंभसः बृहस्पति प्रसूदास्थानो पंचकुंभसः इति नारिकेल फलोदक स्नानं समर्पयामि अभिषेक स्नानम् अत पुरुषो वै नारायण कामे प्रजा सुरेजेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च कं वायुः ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायण प्रजापते प्रजायन्ते नारायणात् द्वादशादित्यो वासक वैकुण्ठभुवनलोकं गमिष्यति सैदं परं पुण्डरीकं विज्ञानगणं तस्मादयमात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनं सर्वभूतस्थमेकं नारायण कारण रूपम् अकार परब्रह्मोहम् एतद् सर्वशिरो योधीयते प्रातर्धीयानो रात्रिकृतं पावन्नाशयति लीमहे गातं यज्ञाय गातं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्वाणिषेभ्यः शन्नोऽस्तु शिवदे शङ्कुष्पदे शान्ति शान्ति शान्तिः हरि ओम् सहस्रशीर्षा सहस्राक्ष सहस्रपात् स भूमिं विश्वतो विश्वा अत्यधिष्ठिताङ्गुलं पुरुष ये वेदं सर्वं यद्भूतं यच्छभव्यं वृदामुदत्तस्येषानः पादोऽस्य विश्वाभूतानि त्रिपादस्य पृथिवी त्रिपादोऽर्ध्वमुदैः पादोऽस्येह भवात् पुनः ततो विश्वञ्चाक्रामतु साधनानशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्य शीदाज्ञं ग्रीष्म युष्मशरद्दविः सप्तास्यासं परिधयः त्रिसप्तसमिदवेच्ये तस्मात् यज्ञात् सर्वभूतः रुचः सामानि जिज्ञरे चन्दागुंसि जिज्ञरे तस्मात् यदुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादाता उच्यते ब्राह्मणोश्चमुखमासीतु बाहुराजन्यकृतः ऊरुतदर्शयध्वैश्च मध्यागुं शूद्रो अजायत चन्द्रमा मनसो जात चक्षुसूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोज्योतमवर्तत पद्भ्यां भूमिर्तिश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि दृष्ट्याभेदं वदास्ते दाता पुरस्काराद्यमुदाजहार चक्रप्रविद्वान् स्वदिशसहस्रः त्वमेवं विद्वानमृतयोहति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि सर्वाणि कृतमान्यासं देहनागं महिमाश्चयन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्य सम्भूतप्रतिवैरसाच्च विश्वकर्मणसमवर्ततादि तस्य कष्टाविधध्रुवमेति वयं तस्य कष्टाविधध्रुवमे तत्पुरुषस्य विश्वमाचारमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसपरस्ताभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्म्यं जनयन्त देवा अग्रे तदब्रुवन् यस्तैवं ब्राह्मणो विद्यात् तस्य देवा असम्पदे ईच्यते लक्ष्मीत्यपत्यौ अहोरात्रे वार्चन् नक्षत्रानुरूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्चन्यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपते
यन्नो स्तुतिपदे चन्द्रविस्पदे ओम शान्तं हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वात्मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं नित्येयं कामस्यं पुरुषानहम् अश्वपूर्वामृतमध्याम् अस्तिनाथप्रबोधिनीं प्रियं देवी उपक्वये श्रीर्मा देवी श्रितां काम्भोः स्थितां हिरण्यप्राकारामाध्वाञ्जलत्नीं ध्रुवन्ते राजा वरुणा ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् శ్రీ జువ్వాడి నరసింహారావు గారి జన్మదినాన్ని పురస్కరించుకొని ఆలయ కమిటీ సభ్యులు ఈరోజు చెట్టు నాటే కార్యక్రమాన్ని ఏర్పాటు చేయడం జరిగింది. అదేవిధంగా సాయినాథునికి వారి పేరు మీద అభిషేకం కూడా నిర్వహించడం జరిగింది. వారెప్పుడు కూడా ఆయురారోగ్యాలతో ఐశ్వర్యాలతో ఉండాలని ఆ భగవంతుని కోరుకుంటున్నాం.